नमस्ते भाई, नमस्कार भाई। भो छात्राः, वयम् एतस्मिन् कालांशे सिद्धांत ज्योतिषस्य सिद्धांत तत्वविवेक नामक ग्रंथस्य पञ्चमं पाठः यः वर्तते शुक्लांश साधनम्, शुक्लांश साधने अन्य दोषाः इति शीर्षकम् अवलम्ब्य पठिष्यामः। तत्र तावत् आदौ जिज्ञासा इयं समुत्पद्यते यत् शुक्लांशसाधनं कस्य, किं शुक्लांशसाधनं कथं भवति, किञ्च तस्य प्रकारः इति। वस्तुतः जानन्ति एव भवन्तः यत् अस्मिन् ब्रह्माण्डे सूर्य एव प्रकाशमान वर्तते। अन्य ग्रहनक्षत्रेषु स्वतेज अभावात् ते अम्बुगोलकाः कथिताः, अतः ते सर्वे अपि ग्रहनक्षत्राणि संलग्नसूर्यकिरणवशादेव प्रज्वलितानि भवन्ति। अतः चन्द्रोऽपि तादृशः एव। चन्द्रस्य यावन्मिते भागे सूर्यकिरणाः लगन्ति तावन् भागः उज्ज्वलः, पुनः तद् इतरदिशि तस्य एव चन्द्रबिम्बस्य सूर्यकिरण अवरोधवशात् तस्य एव छाया समुत्पद्यते। अतः तस्य शुक्लचन्द्रस्य कियान् भागः शुक्लः, कथञ्च तस्य शुक्लता क्रमशः वृद्धिम् आयाति, कथञ्च कृष्णपक्षे शुक्लतायाः ह्रासः भवति इत्यादि सर्वमपि अस्माकं ज्योतिर्विद्भिः, अस्माकम् आचार्यैः विभिन्नमतानुसारं तस्य प्रतिपादनं कृतम् अस्ति। अतः एतेन पाठनेन छात्राणां किं किं वा कुत्र कुत्र कस्मिन् क्षेत्रे लाभः भविष्यति इति आदौ एतस्य पाठस्य उद्देश्यं पश्यामः। अस्य पाठस्य उद्देश्यानि एतानि सन्ति। किमिति वास्तवशुक्लशुक्लवृत्तसाधने छात्राः दक्षाः भविष्यन्ति, तन्नाम तस्य चन्द्रस्य कियान् भागः शुक्लः सञ्जातः, पुनश्च अर्धाधिकः वा अर्धाल्पो वा अर्धं वा इत्यादि सर्वं विधज्ञानं जानेते दक्षाः भविष्यन्ति, पुनः दृश्यादृशवृत्तसाधने कुशलाः भविष्यन्ति। एवम् एतस्मिन् शुक्लाङ्गुलसाधने येषाम् आचार्याणां विभिन्नमतानि सन्ति तेषु मतेषु किम् उचितं किं वा न उचितम् इति ज्ञाने अपि स्मर्ता भविष्यति। तत्र आदौ कमलाकरभट्टस्य शुक्लाङ्गुलसाधनं, पुनः च भास्कराचार्यस्य शुक्लाङ्गुलसाधनं, पुनश्च गणेशदैवज्ञस्य शुक्लाङ्गुलसाधने किं किम् एकमतता, किं किं वैभिन्नता वर्तते इति ज्ञाने भवन्तः पटवः भविष्यन्ति। तत्र तावत् अस्य शुक्लाङ्गुलसाधनस्य किं वासेतस्य कारणम् इति परिचयरूपेण पठामः। तत्र आकाशे सूर्य एव तेजसाम गोलकः, तद् इतराण्य सर्वाण्यपि ग्रहबिम्बानि अनुज्वलानि सन्ति, तानि च सूर्यकिरणानां प्रभावेनैव रात्रौ समुज्वलानि दृश्यन्ते। चन्द्रबिम्बस्य रविबिम्बात् अल्पत्वात् चन्द्रबिम्बोपरि रविकिरणानां पातेन सूर्याभिमुखम् अर्धाधिकं बिम्बं शुक्लम् अर्धाल्पं च स्वच्छाया अन्तर्गतो भवति। अमान्ते रविबिम्बस्य चन्द्रबिम्बोपरि गतत्वात् सहैव स्थितत्वात् चन्द्रस्य ऊर्ध्वखण्डं प्रकाशितम्, अस्माकं च भूस्थित मानवानां दृष्टिसमुखं तद्
अधोखंडम अप्रकाशितम परिवर्तते। अतएव अमंत काले चंद्रबिंबस्य अस्माकं दृश्यभागे शुक्लाभावः भवति। तदनन्तरं स्वस्व कक्षायां चलितयोः रविचंद्रबिंबयोः यथा यथा अंतरं वर्धते तथा तथा एव अस्माकं दृश्यचंद्रभागे शुक्लस्य क्रमशः वृद्धिः संजायते। यदा च स्वचार क्रमात् पुनः सूर्य चंद्रयोः अंतरं षड्भान्तरं भवति किंवा षड राशि तुल्यं भवति तदा सूर्य चंद्रबिंबयोः परस्परं सम्मुख स्थितत्वात् अस्माकं अभिमुखं संपूर्णमपि दृश्य चंद्रबिंबं प्रकाशितं दृश्यते। एवं प्रकारेण अमान्तकाले अस्माकं दृश्य चंद्रबिंबे शुक्लाभावः कथम् इति चेत् तदनन्तरं पूर्णिमानन्तरं सूर्यात् अंतरिते चंद्रबिंबे क्रमशः शुक्लस्य वृद्धिः। पूर्णिमान्तकाले परमान्तरित्वात् शुक्लस्य परमत्वं भवति। पुनश्च सूर्यचंद्रयोः अंतरस्य अपचयत्वात् शुक्लस्यापि अपचयत्वं निश्चितमेव। तेन अमान्ते पुनः अन्तराभावत्वात् तत्रापि शुक्लाभावात् दरीदृश्यते। चंद्रबिंबस्य गोलकत्वात् अर्धालपे शुक्ले शुक्लस्य प्रान्तयोः आकृतिः शृङ्गवद् दृश्यते। यथा हि शुक्लपक्षस्य द्वितीयायां तृतीयायां वा तिथौ चंद्रकलायाः यः आकृतिः स्यात् सा मध्यभागात् विखण्डते चेत् तदा तत्र द्वे शृङ्गे निश्चयेन स्याताम् दरीदृश्यते। अपि एतादृशस्य शृङ्गस्य उत्पत्तिः अर्धालपे शुक्ले एव सम्भवति। तेन तदानीमेव शृङ्गोन्नतेः विचारस्य अवसरः न तदन्यकाले। अस्माकं भूपृष्ठस्थानात् दृष्टिस्थानात् वा चन्द्रबिम्बं परितः कृताभिः स्पर्शरेखाभिः स्पृष्टचन्द्रबिम्बस्य यद् वर्तुलाकृतिः दृश्यते तद् वास्तवदृश्यवृत्तं भवति। सूर्यचंद्रबिंबयोः क्रमस्पर्शरेखाकरणेन च चंद्रस्य सूर्याभिमुखं यद् अर्धाधिको भागो शुक्लो भवति तदैव वास्तवशुक्लवृत्तम् इति कथ्यते। अस्माकं वास्तवदृश्यवृत्ते चंद्रस्य वास्तवशुक्लवृत्तस्य यावान् भागः प्रविष्टः तावान् भागः समुज्ज्वलो दृश्यते। अतो वास्तवदृश्यवृत्तस्य अर्धालपशुक्लावसरे चंद्रबिंबस्य उज्ज्वलयोः द्वयोः शृङ्गयोः मध्ये एकतर उन्नतो अपरश्च नतो भवितुम् अर्हति। तद् उभयोः शृङ्गयोः मध्ये एकतरस्य उन्नतिः शृङ्गोन्नति नाम्ना इति ज्ञायते। उक्तमपि सिद्धान्तत्वविवेके ये च नीरमयः गोला तेजोगोला विवस्वतः स्वल्पः स्युः सर्वत् तद्गोले शौकल्यम् अर्धाधिकं भवेत्। अर्थात् ये नीरमयाः जलात्मकाः बिम्बगोलाः तेजोगोलात् अर्थात् विवस्वतः सूर्यबिम्बात् स्वल्पाः स्युः तेन तत्र सर्वतः गोले अर्धाधिकं शौकल्यं भवति एव निश्चयेन। इदानीं परिलेखरूपेण भवन्तः द्रष्टुमर्हन्ति अत्र यत्र क लिखितमस्ति तत् सूर्यबिम्बस्य व्यासबिन्दुः। पुनश्च म यत्र लिखितमस्ति तत्र चन्द्रबिम्बस्य व्यासबिन्दुः। अत्र प्रत्यक्षरूपेण दृश्यते यत् चन्द्रबिम्बाद् सूर्यबिम्बम् अर्धाधिकम् अधिकं वर्तते। तेन अत्र सूर्यबिम्बात् निःसृतानि रविकिरणानि चन्द्रबिम्बोपरि पतति तेन चन्द्रस्य अर्धाधिकं भागं प्रकाशितं भवति। अत्रापि रत रविबिम्बात् प न व इष्टचन्द्रबिम्बम् अल्पमस्ति।
तेन अबिंदौ सूचीकरणानां योगः शिष्य संज्ञकः तत्र अ प म व इत्यस्मिन् चतुर्भुजे वयं द्रष्टुं शक्नुमः कथम् इति चेत् कोण अ प म समं भवति नवत्यंशमितम् एवमेव कोण अ व म समं भवति नवत्यंशमितम् तेन कोण अ प म योजनेन कोण अ व म समं भवति समं भवति तेन कोण प म व इदं अशीत्यधिक एकशता अंशात् न्यूनं वरिवर्तते अत एव प व भागो अर्धाल्पः प न व भागश्च अर्धाधिकः सिद्ध्यति कथम् उक्तमपि अथ एकनेत्रदृष्ट्या तु गोलो यो दृश्यते बुधैः तद् अर्धाल्पं सदादृश्यं दृष्टे सूत्रान्तरस्थितम् अर्थात् वास्तवचन्द्रसिंहो नति साधने महामहोपाध्याय सुधाकरद्विवेदिना उक्तम् आकाशस्थानां गोलबिम्बानां रूपम् अर्धाल्पमेव एव दृश्यते हस्तानां गोलबिम्बानां रूपम् अर्धाल्पमेव हि लोकाविलोकयन्ति इति स्पष्टं गोलविदां सदा पुनः चित्रमाध्यमेनिदं सुस्पष्टमेव जायते अत्र द्रीनाम दृष्टिस्थानं पुनः स्प एकं स्पर्शबिन्दुः यत्र सूर्यबिम्बस्य पाल्याम् अस्माकं दृष्टिसूत्रं स्पर्शं भवति पुनः द्रिस्प समं भवति द्रिस्प एकं बराबर एक धरातल गत स्पर्श रेखे भवतः द्री के समं भवति दृष्टि सूत्रम के नाम चंद्र बिंब गर्भ केंद्रम अत्र द्री स्प के स्प इत्यस्मिन् चतुर्भुजे कोण द्री स्प के पुनः कोण द्री स्प वन के कोणयोः समकोणत्वात् पुनः कोण द्रिस्प के कोण द्रिस्पवन के इत्यस्मिन् योजनेन द्वौ समकोणौ भवतः पुनः तद् अशीत्यधिक एक शतांश तुल्यं भवति चतुर्भुजे कोण चतुष्टय योगस्य चतुः समकोण समत्वात् स्प के स्पवन इत्येतद् अशीत्यधिक एक अंशात् न्यूनं वरिवर्तते इति तु सिद्धमेव तेन दृश्य भागो अर्धाल्प एव इति अवगन्तव्यम् अनन्तरं वयम् एतस्य पाठस्य वृत्तचित्रं समक्षीभूत्वा पश्यामः तदपि स्पष्टमेव उक्तमपि मूलश्लोकत्वेन प्रभाधिकारोदितवदग्रहार्कान्तरं तु हि अव्यर्कविधुं प्रकल्प्य कार्यं तु बिम्बान्तरसूत्रमार्यैः चन्द्रार्कयोऽन्तरक्रं स्फुटं च तदन्तरजयारविकर्णनिहनि चन्द्रार्कबिम्बान्तरसूत्रभक्ता लब्धस्य चापं विदुवृत्तसंस्थं तदभागतिथ्यंशमितं सितं स्यात् आद्ये तथा अन्ते च पदे स्फुटाख्ये चन्द्रार्कजाते विवरे तदैव अर्काद्विशुद्धं च यथागतं स्यात् सितं द्वितीये च पदे तृतीये पतन्यथ तिज्यकयोक्तपदाद्ये चापभागास्तिभतो विशुद्धा
आद्यं चतुर्थं त्रिभयुक्त भागः द्वितीयकं च अथ तृतीयकं च। अत्राचार्येण श्लोकमाध्यमेन इदं सुस्पष्टं क्रियते। इदानीं एतस्य श्लोकस्य व्याख्यारूपेण वयं पश्यामः। इह तु शुक्लांश साधन प्रसंगे तु प्रभादिकारोदितवत् ग्रहान् अरकंतरम् छायादिकारोदित वदैव ग्रह सूर्यांतरम् व्यर्क विधुं प्रकल्प्य। नाम सूर्य चंद्रयोः अंतरम् कृत्वा आर्यैः नाम ज्योतिर्विधिभिः सिद्धांत गणकैः विमान्तरम् सूत्रम् तु कार्यम्। विमान्तर सूत्रम् नाम रविचंद्र बिंब केन्द्रांतर बद्ध सूत्रम् कर्तव्यम्। चंद्रार्कयोः अंतरम् स्फुटम् च। चंद्रार्कयोः रविचंद्रयोः यद् अंतरम् तद् स्फुटम् स्पष्टम् भवति इति ज्ञातव्यम्। तरंत्रजया नाम स्पष्टांतरांश जया रविकर्ण निहनी रविकर्ण गुणिता चंद्रार्क बिंबांतर सूत्र भक्ता सूर्य चंद्र बिमांतर सूत्र विभाजिता तदा लब्धस्य चापम विदुवृत्त संस्थम। यद लब्धस्य चापम भवति तद चंद्रमंडल स्थितम भवति। तद भाग तिथ्यंश मितम सितम स्यात् चंद्र मंडलस्थ सितांशाः पंचदश मिताः स्यु। अर्थात अर्काद विशुद्धम च यथागतम सितम आद्ये तथा अन्ते च पदे स्फुटाख्ये चंद्रार्क जाते विवरे तदैव स्यात्। नाम सूर्यात रहितस्य चंद्रस्य चितांशाः प्रथम पादे चतुर्थ पादे च रविचंद्रयोः सितवृत्तीयंतरम् त्रिज्यकयाक्त पदाद्ये पदानि आद्यं चतुर्थं चापभागाः त्रिभतो विशुद्धा त्रिज्यकया उक्त पद्यम माध्यमेन प्रथमं पादे चतुर्थ पादे च सितांशाः त्रिभतो रहिता कार्या। त्रिभतः नाम नवत्यंशतः रहितः कार्या। तथा च द्वितीयकं तृतीयकं च त्रिभयुक्त भागाः नाम अथ च द्वितीयपादे पुनश्च तृतीयपादे सितांशाः नवत्यंशयुक्ताः अस्माभिः कार्याः भवन्ति। इदानीम् एतस्य सरलार्थरूपेण पश्यामश्चेत् छायादिकारोक्तवत् एव ग्रहान्तरं व्यर्कविधुं कृत्वा विमान्तरसूत्रानयनं कार्यं तथा रविचन्द्रयोः सितवृत्तीयन्तरं च अस्माभिः ज्ञातव्यं पूर्वम्। तेषां स्पष्टान्तरांशानां ज्ञा रविकर्णगुणिता पुनः विमान्तरसूत्रविभाजिता च कार्या। तदा चन्द्रमण्डलस्थ चापांशाः पञ्चदशमिताः भवन्ति। चन्द्रस्य सितांशाः त्रिजिन्दुकर्णहतिरककर्णोद्धृता आप्तचापांशविहीनखङ्का इत्यनेन प्रथमे पादे चतुर्थे पादे च सितांशाः नवत्यंशैः रहिता कार्यः। तथा द्वितीये पादे तृतीये पादे च क्रमशः सितांशाः नवत्यंशयुक्ताः कार्यः। तदा वास्तवसितांशाः आयन्ति। एवं प्रकारेण आचार्येण अत्र क्रमशः अस्य उत्पत्तिः प्रतिपादिताः अस्ति। अस्य उत्पत्तौ इदं परिलेखरूपेण भवन्तः सामान्यतया अवगन्तुं शक्नुवन्ति यत् अत्र भू नाम पृथ्वी वर्तते। पुनः यत्र च लिखितमस्ति तद् चन्द्रबिम्बस्य केन्द्रं वर्तते। पुनः भू च चन्द्रकर्णः। पुनः यत्र र लिखितं तत्र सूर्यः नाम रविः। अतः भूर नाम रविकर्णः। पुनः चर नाम रविकर्णः अत्र लिखितमस्ति। पुनः कोणे च भूर शीतवृत्तीयान्तरं वरिवर्तते। अथ अत्र
ज्या कोण भू च र कथम प्राप्यते चेत विमांतर सूत्रे यदि ज्या च भू र इति तरीही भू र इत्यस्मिन् किम् अत्र स्वरूपोत्थापनेन यदि विमांतर सूत्रे स्पष्ट अंतरांश लभ्यन्ते तरीही रविकरणेन किम् तु स्पष्टमेव शुक्लांगुलानयनम् सिद्ध्यति। एतद् सर्वमपि शुक्लांगुलानयनम् प्राचीन वद एव कथमिति चेत भू च चंद्रकरणोपरि पंच त्रिपंचाशत् लंबरेखा कार्या तत्र भूसमुखम् ई न उ बाघार्ध प्राचीन मतेन दृश्यम् तथा चर विमांतर सूत्रोपरि न ल लंबरेखा कार्या ततः ल उ न ल ऊन भागार्ध शुक्लम् तेन अत्र दृश्य भागांतर एतस्यैव शुक्ल भागस्य दृश्य शुक्लवदत्वात् ऊन भागः शुक्लः वर्तते। पुनश्च अत्र अ च उ समं नवत्यंशमितं भवति तदैव र च न उभयत्र र च उ कोण विशोधनेन अ च र इत्येवम् उ च न इति समं भवति यतो हि कोण अ च र सितांशाः वास्तवा एव वर्तन्ते। तत्र प्राचीन मते नवत्यंश मित सितांशे षडंगुल शुक्ला शुक्ल अवलोकनात् इदं स्पष्ट रूपेण ज्ञायते यद् षड अंगुलानि यदि नवत्यंशे हि विभज्यते तदा इष्ट सितांशाः शुक्लानयनम् आयाति। पुनः इष्टसितांशाः यदि नवत्यंशं षड्विर्विभज्यते तदा शुक्लालयनं भवति। पुनः आचार्येण इन्दुसितांशाः पञ्चदशभिः यदि विभज्येत तदा शुक्लाङ्गुलनयनम् अत्र प्रतिपादितमस्ति। पुनः द्वितीये तृतीये पदे च यथागतं सितं रविशुद्धं सद् वास्तवं सितम् इति तु स्पष्टमेव। अत्र प्रथम पदे चतुर्थ पादे च नवत्यंशाद् चापांशाः विशोधनेन वास्तवसितांशाः आयन्ति। पुनः चतुर्थ पादे अपि नवत्यंशाः चापांशात् विशोधनेन वास्तवसितांशाः आयन्ति। पुनः द्वितीय पदे तृतीय पदे च नवत्यंश अंशाः चापांशे योजनेन वास्तवसितांशाः आयन्ति। पुनः तृतीयपादे अपि एवमेव प्रकारेण भवति। सूर्यसिद्धान्ते अपि शुक्लाङ्गुलसाधनं कृतमस्ति आचार्येण। कथमिति सूर्यबिम्बाङ्गुलभ्यस्तं हृतं द्वादशभिः स्फुटम् अर्थात् सूर्यरहितचन्द्रस्य कलाः नवशत विभाजिते सति मध्यमं शुक्लं भवति। मध्यमं शुक्लं चन्द्रबिम्बाबिम्ब अङ्गुलात्मकेन गुणितं द्वादशभिः भाजिते सति वास्तव अङ्गुलात्मकं शुक्लमानम् अस्माकं समीपे आयाति। पुनः अस्य विषस्य विस्तृतरूपेण वयं स्पष्टरूपेण यदि अवगच्छामः तर्हि अमावस्यायाः समाप्तिकाले सूर्यचन्द्रौ राश्यंशकलाविकलासु तुल्यत्वात् तयोरन्तराभावः निश्चयेन भवति तदा शुक्लस्य अपि अभावः। पुनः पूर्णिमान्ते एषा विपरीतपरिस्थितिः भवति। कथमिति समाप्तिकाले पूर्णिमासमाप्तिकाले सूर्यचन्द्रयोः अन्तरं षडराशितुल्यं भवति तदा सम्पूर्णः चन्द्रबिम्बं शुक्लं भवति। मध्यमं मानेन चन्द्रबिम्बमानं द्वादश अङ्गुलात्मकं भवति। अतो मध्ये अनुपातात् मध्यं शुक्लाङ्गुलम् इति आयाति। यदि षडराशितुल्यसूर्यचन्द्रार्कान्तरेण द्वादशाङ्गुलं शुक्लं भवति
तदा इष्ट सूर्य चंद्रांतर कलाबी ही नितरामेव समीचीनम्। अनुपातस्य एक रूप गतित्वात् शुक्लांगुलस्य प्रतीक्षण विलक्षण वृद्धित्वात् इदं सिद्ध्यति। अत्र नवीन दृशा असंगतम अपि बिंबार्धमिदं सीतमानं प्राचीनांगीकरणात्। पुनः क्षेत्र प्रदर्शनेन इदं अवलोकयन्तु तावत्। अत्र च नाम चंद्रबिंबस्य केन्द्रम्, भू नाम अस्माकं भू पृष्ठभागः, अतः भूच अत्र चंद्रकरणः, र नाम रविः, पुनः र भू नाम रविकरणः, चर द्वयोः सूर्यचंद्रयोः विमान्तरं सूत्रम्, अतः कोण च भू र स्पष्टांतरांश तुल्यमेव सिद्ध्यति। पुनः एते एव स्पष्टांतरांशाः अस्माभिः ज्ञेयाः आसन्। इति सर्वमपि आचार्येण क्रमशः एकैकशः विषयाः प्रतिपादिताः सन्ति। पुनः अस्य विषयस्य सारांशरूपेण वयम् इदमेव वक्तुं शक्नुमः यत् चन्द्रबिम्बस्य रविबिम्बात् अल्पत्वात् चन्द्रबिम्बोपरि रविकिरणानां पातेन सूर्याभिमुखम् अर्धाधिकं बिम्बं शुक्लं भवति। पुनः स्व छाया अंतर्गत भागो अर्धालपमेव वर्तते। रविचंद्रयोः स्वस्व गोलस्थबिम्बयोः परितः कृताभिः क्रमस्पर्शरेखाभिः स्पृष्ट चंद्रबिंब प्रदेशस्य वृत्तत्वं सिद्ध्यति। तदैव वृत्तं वास्तव शुक्लवृत्तं इति ज्ञेयम् अस्माभिः। कथमिति चेत् यदि द्वादशं सूर्य चंद्र अंतरकलाभिः संगुण्य षड्राश्य अष्टादशशतकलाभिः संगुण्य विभज्यते, तदा किं भवति? द्वादश गुणित सूर्य चंद्रांतरकलाः दस सहस्राधिक अष्टशतकलाभिः विभज्यते। तेन किं सिद्ध्यति? सूर्य चंद्रांतरकलाः नव शतकलाभिः विभज्यते चेत् अस्माकं इदं मध्यम शुक्लांगुलं मध्यम बिंबात्मकं मानेन साधितम्। अत्र मध्यमं बिंबात्मकं मानं द्वादश अंगुलात्मकं चंद्रबिंबं स्वीकृतम्। परम अपेक्षितः तु स्पष्ट बिंबमानेन शुक्लं तत् साधनार्थम् आयासः क्रियते। यदि द्वादशंगुलात्मक बिंबेन इदं मध्यम शुक्लं प्राप्यते तदा इष्टचंद्रबिंबेन किमिति? अनुपातेन इदं स्पष्टं अंगुलात्मकं शुक्लं। यदि मध्यमं शुक्लमानं स्पष्टचंद्रबिंबा अंगुलात्मकमानेन संगुण्यते पुनः द्वादशभिः विभजते चेत् अस्माकं समीपे वास्तविक स्पष्ट शुक्लं आयाति। अत्र यदि चंद्रो अपि क्रांतिवृत्ते गच्छेत् तदा सूर्यचंद्रयोः स्थानीय अंतर्वशादेव शुक्लांगुलानयनं कर्तुं शक्यते। परञ्च चंद्रस्य क्रांतिवृत्तात् शरांतरे स्वविमण्डलवृत्ते भ्रमणकारणात् स्थानीय अंतरेण वास्तवं शुक्लांगुलानयनं नोपयुक्तम् इति अस्माभिः अवगन्तव्यम्। यतः सूर्य चंद्र केंद्र प्रोतवृत्ते एव चंद्रकेंद्रं तत् शुक्लं च, अतः शीतवृत्तीयान्तरवशादेव शुक्लांगुल साधनं समुचितम्। अत्र वास्तव चंद्र शिंगोन्नति साधने शुक्लांगुल विषये कथितं प्राचीनाचार्यैः अंशातु अंशानुपातेन शुक्लांगुलं यद् आनितं तद् दृष्टिस्थानाद् चंद्रबिंबं परितो या स्पर्शरेखा भवेयुः ताभिः स्पृष्टचंद्रबिंबप्रदेशे वृत्ताकारो भवत्येव। स एव वृत्ताकारप्रदेशो वास्तवदृश्यवृत्तं भवति। पुनः सारांशरूपेण यदि द्वादश अंगुलात्मकं बिंबं बिंबेन
इदं मध्यम शुक्लं प्राप्यते तदा इष्टचंद्रबिंबेन वास्तव स्पष्ट शुक्लं तु निश्चयेन आगमिष्यति एव। प्राचीनैः अंशानुपातेन शुक्लांगुलं यद् आनीतं तन् नितराम असमीचीनम् आसीद। अनुपातस्य एक रूप गतित्वात् शुक्लांगुलस्य प्रतिक्षणं विलक्षण वृद्धित्वात् इदं सर्वमपि सिद्धं वरिवर्तते। पुनः अत्र ये अपि विषयाः आचार्यैः स्वस्व सिद्धान्तानुगुणं प्रतिपादितं तेषां सर्वमपि विवेचनं क्रमशः एकैकशः भवतां पुरतः प्रतिपादितः। इत्यनेन भवन्तः किं समीचीनं किम् असमीचीनम् इति तु भवन्तः स्पष्टम् अवगन्तुं शक्नुवन्ति इति तावत् उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।